మ్యూట్ లో ఉన్నారు అమ్మగారు, మ్యూట్ లో ఉన్నారు మేడం, మ్యూట్ లో ఉన్నారు మేడం. क्षम्यताम्। अस्तु, प्रथमं प्रार्थनां कुर्मः, अनन्तरं सम्भाषणकक्षार्थं सर्वेषां स्वागतं पुनः एकवारं। प्रथमं प्रार्थनां कुर्मः। अस्तु, अद्यतन नूतन गीतम्। अस्तु, मनसा सततं स्मरणीयं, वचसा सततं वदनीयं, लोकहितं मम करणीयं, लोकहितं मम करणीयं, न भोगभवने रमणीयं, न च सुखशयने शयनीयम्, अहर्निशं जागरणीयं, लोकहितं मम करणीयं, न जातु दुःखं गणनीयं, न च निजसौख्यं मननीयं, कार्यक्षेत्रे त्वरणीयं, लोकहितं मम करणीयम्, दुःखसागरे तरणीयं, कष्टपर्वते चरणीयं, विपत्तिविपिने भ्रमणीयं, लोकहितं मम करणीयं, गहनारण्ये घनान्धकारे बन्धुजनाये स्थिता गह्वरे, तत्र मया सञ्चरणीयं, लोकहितं मम करणीयं, मनसा सततं स्मरणीयं, वचसा सततं वदनीयं, लोकहितं मम करणीयं, लोकहितं मम करणीयं, लोकहितं मम करणीयं, लोकहितं मम करणीयम्। अस्तु, परोपकारार्थम् इदं शरीरं। सर्वे जानन्ति खलु आर्ष्य वाक्कु। अस्तु, प्रथमं सर्वनाम शब्दाः पूर्वमेव ज्ञातवन्तः। सः, एषः, सः, एषः, सा, एषा, तत्, एतत्। सर्वे कृपया वीडियो उद्घाटयतु। पुनः एकवारं स्मरणं कृत्वा अग्रे गच्छामः। प्रश्नः अस्तु, सर्वे म्यूट् करोतु कृपया, म्यूट्। अस्तु, सर्वे वीडियो रावट्లేదు మేడం। सर्वे सम्यक् रूपेण दर्शयति वा चित्रम्? अस्तु, रामः, एषः रामः, एषः नास्ति, प्रथमं पुल्लिङ्गशब्दाः। अस्तु, अनन्तरम् एषः योजयित्वा पुनः वदामि। अस्तु, रामः, कृष्णः, कृष्णः, गणेशः, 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 शिवः, हनुमः, वेंकटेश्वरः, वेंकटेश्वरः, वेंकटेश्वर नास्ति, वेंकटेश्वरः। वेंकटेश्वरः, रूपेण वदतु। अस्तु, भगत सिंह, सुभाषः अथवा सुभाष चंद्र बोसः, सुभाष चंद्र बोस, बालगंगाधर तिलकः, बालगंगाधर तिलकः,
राघवेन्द्रः शङ्कराचार्यः शङ्कराचार्यः శంకరాచార్య आदिशङ्कराचार्यः आदिशङ्कराचार्यः వివేకానందః विवेकानन्दः विवेकानन्दः पुनः आञ्जनेयः आञ्जनेयः अपि अस्ति वयं प्रथमं पुल्लिङ्गशब्दाः परिचयं जानीमः एतत् आञ्जनेयः अस्तु एकनिमिषं पुनः प्रथमं पञ्च पुल्लिङ्गशब्दाः वदन्तु चषकः चषकः नास्ति व्यक्तिपरिचयः नामपद व्यक्तिपरिचयः अस्तु रामः शिवः आञ्जनेयः शिवः ఆంజనేయः బాలగంగాధర తిలకः बालगंगाधर तिलकः గణేశः చంద్రభూషः వివేకానందः विवेकानन्दः अस्तु धन्यवादः आदिशङ्कराचार्यः उत्तमम् अन्ये अपि स्त्रीलिङ्गशब्दाः अस्तु सीता सीता देवी सीता शारदा देवी देवी राधा सरस्वती దేవి समानं भवति अस्तु पार्वती गौरी पार्वती पंच स्त्रीलिंग व्यक्ति नामानि वदन्तु सीता सरस्वती लक्ष्मी कल्याणी रजनी मणि भारती सर्वे स्त्रीलिंग शब्दाः अस्ति अन्नपूर्णा अरुणकुमारी राजेश्वरी श्यामला अस्तु धन्यवादः कृष्णवेणी अनुराधा अनुराधा नास्ति अनुराधा అనురాధ అనొచ్చు కదండి అనురాధ सर्वे नामानि संस्कृतमेव अस्ति अस्तु सर्वे दृश्यते वा पत्रम् अस्तु పుస్తకం पत्रं पुस्तकं ఫలం పుష్పం పుష్పం జలం కందుకం కందుకం सम्यक् रूपेण अस्तु కందుకం अन्ये वदतु कङ्कतं वस्त्रं చషకం पञ्चपदानि आभरणं व्यजनं फलं వస్త్రం వస్త్రం अर्थं किं महोदय व्यजनम् अभवत् अन्ये नूतनशब्दाः भिन्नं शब्दाः वदन्तु व्यजनम् अर्थं किं महोदय व्यजनं व्यञ्जनं नास्ति व्यजनं आभरणं सम्यक् जानाति सर्वे महिलाः जानाति आभरणं बङ्गारं उपनेत्रं
जलं वातायनं वातायनम् अस्तु अन्ये सम्यक् पर्याप्तं धन्यवादः अहमपि सर्वनामशब्दाः इत्युक्ते सः इत्युक्ते वस्तु दूरे अस्ति चेत् सः समीपे अस्ति चेत् एषः पुनः एकवारं एषः रामः एषः रामः सर्वे हस्तं दर्शयतु सः रामः एषः रामः अस्तु एषः कृष्णः सर्वे करोतु सर्वे हस्तं दूरे करोतु हस्तं सः एषः गणेशः गणेशः सः गणेशः एषः गणेशः अस्तु अहम् एकं चित्रं दर्शयामि अहं पृच्छामि एषः सः योजयित्वा वदतु अस्तु अहं नाम आह्वयामि कल्याणी भगिनी अस्ति वा सर्वे कृपया म्यूट कुर्वन्तु कल्याणी भगिनी अस्तु एषः కనిపించట్లేదు క్లియర్ నాట్ క్లియర్ శివః ఏషः శివः సహ శివः సः శివः उत्तमम् उत्तमम् अन्ये राजेश्वरी भगिनी एषः हनुमानः राजेश्वरी भगिनी महोदय राजेश्वरी भगिनी अस्तु वदतु एषः हनुमानः एषः हनुमः हनुमः नास्ति आञ्जनेयः एषः आञ्जनेयः सः आञ्जनेयः आञ्जनेयः उत्तमं धन्यवादः अन्ये भवानी भगिनी एषः वेङ्कटेश्वरः सः वेङ्कटेश्वरः उत्तमम् अनुपमा भगिनी महोदय మేడం కనిపించట్లేదు మేడం భగత్ సింగ్ ఏషः భగత్ సింగ్ भगत् सिंह नास्ति पुनः सिंहः एषः भगत् सिंहः अस्ति अस्ति नास्ति दर्शयतु हस्तं सः भगत् सिंहः सः भगत् सिंहः एषः भगत् सिंह भगत् सिंहः पुनः वस्तुं दर्शयामि CSR मूर्ति महोदय अस्ति वा एषः सः योजयित्वा वदतु నాట్ ఏబుల్ టు సీ కనబడట్లేదు ఏషः
दर्शयति वा? संस्कृतं दर्शयति महोदय। अस्तु अस्तु नाम अस्तु चषकः चषकः वदतु CSR मूर्ति महोदय। एषः चषकः। अस्तु सः चषकः। सः चषकः एषः चषकः। अस्तु धन्यवादः। अहम् अपि प्रश्नं पृच्छामि वदन्तु। एषः कः? एषः कः? अहम् उत्तरं ददामि, सावधानेन प्रथमं शृण्वन्तु अनन्तरं वदन्तु। एषः कः? एषः चषकः। सः कः? सः चषकः। एषः कः? सः कः? एषः कः? सर्वे वदन्तु एषः कः? उत्तरं न वदन्तु, प्रश्नम्। एषः कः? एषः कः? सः कः? एषः कः? एषः चषकः। उत्तरं न वदन्तु। केवलं एषः कः? एषः सः कः? अस्तु दर्शयतु। पुनः एकं वस्तुं दर्शयामि। एषः कः? एषः दीपः। एषः दीपः। सः दीपः। एषः कः? एषः घटः। एषः घटः। सः कः? सः घटः। सः घटः। सम्यक्, उत्तमम्। एषः कः? चमसः। एषः कः? क्षम्यतां, सः कः? चमसः। सः चमसः। पुनः एषः चषकः। एषः कः? एषः कः? एषः चषकः। चषकः। अस्तु अस्तु एकं चषकः कः? सर्वे शृण्वन्तु। शृण्वन्तु, सर्वे शृण्वन्तु, अनुवदन्तु अनन्तरं एषः कः? उत्तरं एषः चषकः कः? चषकः कः? सः चषकः। दीपः। दीपः कः? एषः दीपः।
दीपः सः दीपः सः दीपः एषः सः दीपः सः दीपः दीपः सः बृहद्दीपः सर्वे म्यूट् मध्ये भवन्तु अहम् एकं नाम वदामि अस्तु सर्वे म्यूट् मध्ये भवन्तु म्यूट् कुर्वन्तु अर्चना भगिनी घटः कः एषः घटः अर्चना भगिनी एव अस्तु लक्ष्मी भगिनी अनन्तरम् अहं पृच्छामि अस्तु अर्चना भगिनी एषः कः एषः घटः घटः कः एषः घटः सः घटः सः एषः। कः सः घटः घटः कः घटः सः सः घटः त्रीणि प्रश्नानि प्रथमं शृण्वन्तु एषः कः एषः कः उत्तरम् एषः घटः घटः कः एषः घटः अस्तु कः घटः समानं समानं कः घटः एषः घटः समानमेव सः घटः कः सः घटः सः घटः सः कः सः घटः अस्तु धन्यवादः अनन्तरं प्रश्नं पृच्छतु सर्वे प्रश्नं पृच्छतु अहं वस्तुं दर्शयामि एकमेकं प्रश्नं पृच्छतु अस्तु अहम् एषः सः प्रश्नं पृच्छतु अस्तु मारेल्ल लक्ष्मी भगिनी प्रश्नं पृच्छतु एषः कः एषः चषकः चषकः कः चषकः कः चषकः कः एषः चषकः चषकः कः कः चषकः चषकः कः कः चषकः समानं भवति अस्तु पुनः प्रयत्नं करोतु स्वल्पमेव मन्दं मन्दं प्रयत्नं करोतु आगच्छति सः चषकः सः नास्ति एषः चषकः प्रश्नं पृच्छतु चषकः कः एषः एकं लक्ष्मी भगिनी प्रश्नं पृच्छतु अनन्तरं सर्वे कृपया म्यूट् मध्ये भवन्तु अस्तु चषकः कः चषकः कः एषः चषकः द्वितीयं प्रश्नम् एषः चषकः एषः चषकः अस्ति एषः कः सारी मैडम एषः कः एषः चषकः कः चषकः कः चषकः समानं प्रथमं प्रश्नम् एषः कः चषकः कः चषकः अस्तु सः कः सः कः सः चषकः अस्तु द्वितीयं चषकः कः अस्तु सः चषकः तृतीयं कः चषकः समाप्तं चषकः कः कः चषकः चषकः कः सः चषकः सः चषकः अस्तु सर्वे अवगतं वा पुनः एकवारम् अभ्यासं कुर्मः अनन्तरम् अन्ये राजेश्वरी श्रावणी भगिनी सर्वे कृपया उत्तरं ददातु अस्तु प्रथमं वदतु एषः दीपः एषः नास्ति प्रथमं नाम वदतु दीपः एकम् राजेश्वरी भगिनी प्रश्नं पृच्छतु एषः कः एषः चषकः चषकः नास्तु दीपः चषकः नास्ति क्षम्यताम् एषः दीपः दीपः एषः कः दीपः
धन्यवादः। दीपः कः? एषः दीपः। तृतीयं हम्म। सः कः? सः नास्ति, एषः। एषः कः? दीपः कः? कः दीपः? अस्तु समानं अस्तु भवति। महोदय, कः दीपः? कः दीपः? अस्तु। सः कः? सः दीपः। दीपः कः? सः दीपः। कः दीपः? दीपः दीपः कः? दीपः, सः दीपः। अस्तु महोदय। अस्तु, सम्यक् अवगतं वा सर्वे? गृहमध्ये वस्तुं दर्शयतु, अहं पृच्छामि। गृहमध्ये कोऽपि वस्तु समीपे अस्ति चेत् दर्शयतु, अहं पृच्छामि। लेखनी अंक कूपी। अभिनयं कृत्वा अर्चना भगिनी। कूपी। सः इत्युक्ते फिंगर। सः कूपी। एषः कूपी। पुल्लिङ्गशब्दाः। कूपी स्त्रीलिङ्गमपि अस्ति, पुल्लिङ्गशब्दाः अभ्यासं कुर्मः। प्रथमं पुल्लिङ्गशब्दाः रामः, कृष्णः। चित्रमस्ति चेत् एषः गणेशः, एषः श्रीनिवासः, गोविन्दः, वेङ्कटेश्वरः। एषः अभिनयं कृत्वा वदन्तु। एषः एषः कः? एषः सः वेङ्कटेश्वरः। मम कृते सः वेङ्कटेश्वरः। सः कः? सः वेङ्कटेश्वरः। अवगतं वा? सः दूरे अस्ति चेत्, एषः समीपे अस्ति चेत्। एषः सः पुल्लिङ्गशब्दाः, विसर्गः अस्ति। एषः सः, एषः सः। कः प्रश्नवाचकशब्दाः। कः सर्वे वदन्तु। मॉड्युलेशन। अस्तु, धन्यवादः। अन्ये कोऽपि प्रयत्नं कर्तुम् इच्छति वा? विसर्गा नास्ति। सा एषा
सा नास्ति एकनिमिषं कल्याणी भगिनी अहं वदामि एषा छुरिका एषा सा छुरिका लेखनी एषा लेखनी लेखनी नास्ति अंकनी अंकनी एषा अंकनी सा अंकनी पुनः एषा अंकनी सा अंकनी पर्याप्तम् एषा लेखनी लेखनी नास्ति लेखनी మహోదయ లాస్ట్ కి ఒకసారి మీరు చెప్పండి మహోదయ క్లమ్జీగా ఉంది सर्वे म्यूट मध्ये भवन्तु सर्वे म्यूट कुर्वन्तु ए नाम वदतु पेटिका अस्तु सम्यक् धन्यवादः एषा पेटिका म्यूट मध्ये वदन्तु एषा पेटिका सा पेटिका सा पेटिका एषा पेटिका सा पेटिका एषा छुरिका सा छुरिका एषा लेखनी सा लेखनी एषा अंकनी कर्तरी एषा योजयित्वा एषा कत्तरी सा कर्तरी नास्ति तकार तकार से कर्तरी रकार तकार संयोगम कर्तरी एषा कर्तरी एषा कर्तरी अहं नूतन अभ्यासं कुर्मः प्रश्नवाचकम् अस्तु पेटिका प्रथमं शृण्वन्तु उत्तरं न वदतु अहं वदामि अनन्तरं वदन्तु अस्तु एषा पेटिका एषा का एषा पेटिका पेटिका का एषा पेटिका एषा का एषा पेटिका सा पेटिका सा पेटिका सा का सा पेटिका पेटिका का सा पेटिका पुनः एकवारम् अहं वदामि शृण्वन्तु म्यूट मध्ये वदन्तु कोलाहलं मास्तु एषा छुरिका एषा छुरिका एषा का एषा छुरिका छुरिका का
एषा छुरिका का छुरिका एषा छुरिका छुरिका अवगतम् अस्तु चक्रलक्ष्मी महोदये भगिनी महोदय चक्रलक्ष्मी सा भगिनी। सा हम्म, सा छुरिका प्रश्नम् एषः एषः सा प्रश्नं छुरिका पृच्छतु। सा का अन्ये नास्ति कृपया अन्ये नास्ति चक्रलक्ष्मी भगिनी प्रयत्नं करोति कृपया समयं ददातु सा छुरिका कः सा सा का उत्तरं सा छुरिका छुरिका का प्रश्नं पुनः छुरिका छुरिका का छुरिका का छुरिका नास्ति सा छुरिका सा स्वामी सारी सा छुरिका सा छुरिका चिन्ता मास्तु पुनः प्रयत्नं करोति एकनिमिषम् अहम् एकमपि वस्तुं दर्शयामि प्रयत्नं करोतु प्रथमं नाम वदतु अनन्तरम् एषा योजयित्वा वदतु अनन्तरं प्रश्नं पृच्छतु कर्तरी एकनिमिषं चक्रलक्ष्मी भगिनी कर्तरी अस्तु एषा का एषा कर्तरी एषा कर्तरी प्रश्नम् एषा का एषा का एषा कर्तरी कर्तरी का एषा एषा कर्तरी कर्तरी का कर्तरी एषा एषा कर्तरी अस्तु अर्चना भगिनी सा कर्तरी सा कर्तरी तरी सा कर्तरी कः कर्तरी प्रश्न अभिनयं कर्तरी सा कर्तरी सा कर्तरी का किं प्रश्नवाचकशब्दाः कः पुल्लिङ्गशब्दाः का स्त्रीलिङ्गशब्दाः किं नपुंसकलिङ्गशब्दाः अस्तु सा कर्तरी सा कर्तरी सा कर्तरी कर्तरी का सा कर्तरी सा कर्तरी सा कर्तरी अस्तु अवगतं चिन्ता मास्तु महोदय अहं वदामि अनुराधा भगिनी वदतु कृपया वीडियो उद्घाटयतु महोदय सर्वे सिद्धा भवतु मेकअप सिद्धा भवतु वीडियो उद्घाटयतु लेखनी एषा लेखनी एषा का एषा लेखनी द्वितीयं प्रश्नं सा का एषा एषा का एषा का एषा का लेखनी एषा लेखनी अस्तु द्वितीयं प्रश्नं का लेखनी लेखनी का लेखनी का सर्वे कृपया म्यूट मध्ये भवन्तु अनुराधा भगिनी केवलं वदतु अनन्तरं सर्वे अपि अवकाशं ददाति अस्तु अनुराधा भगिनी चिन्ता मास्तु लेखनी भगिनी कृपया म्यूट मध्ये भवन्तु लेखनी एषा लेखनी एषा का
का लेखनी का लेखनी नास्ति हाँ, का हाँ, लेखनी हाँ, एषा लेखनी ध्वनि परिवर्तयतु प्रश्नं पृच्छति चेत् का लेखनी नास्ति का लेखनी का लेखनी का लेखनी एषा लेखनी तृतीयं प्रश्नं महोदय आप सा का अस्तु कोलाहलं भ्रमः मास्तु प्रथमं शृण्वन्तु प्रथमम् अहम् एकवारम् अपि वदामि शृण्वन्तु एषा लेखनी त्रीणि प्रश्नानि एषा का प्रथमप्रश्नः लेखनी का द्वितीयं प्रश्नं का लेखनी तृतीयं प्रश्नम् अस्तु उत्तरं प्रथमम् उत्तरं वस्तुमुत्तरं द्वितीयम् एषा अस्ति वा सा अस्ति वा उत्तरम् आगच्छति सर्वे जानन्ति खलु अवगतं वा सर्वे प्रश्नः अस्ति चेत् पृच्छतु नो चेत् अनन्तरं शान्तिमन्त्रम् अनन्तरम् अस्तु महोदये एकम् अभ्यासं सरस्वती भगिनी सरस्वती भगिनी अभ्यासं कुर्मः प्रथमम् अस्तु वदतु कत्तरी एषः कत्तरी एषा का कानि एषा का एषा कत्तरी द्वितीयं प्रश्नं का एषा कर्तरी का एषा कत्तरी का कत्तरी एषा कत्तरी उत्तमं सा कर्तरी प्रथमं का कर्तरी द्वितीयं कत्रिका कत्तरी तृतीयं कत्तरी का सा कर्तरी प्रथमं द्वितीयं का कर्तरी तृतीयम् अस्तु का कर्तरी सा कर्तरी सा कर्तरी कर्तरी का सा कर्तरी अस्तु धन्यवादः उत्तमम् अनन्तरम् अहं अन्ये नपुंसकलिङ्गशब्दाः प्रति गच्छामि प्रथमम् अहं वदामि शृण्वन्तु सर्वे म्यूट् मध्ये भवन्तु अस्तु एतत् कन्दुकम् एतत् कन्दुकम् एतत् कन्दुकम् तत् कन्दुकम् तत् कन्दुकम् एतत् कन्दुकम् तत् कन्दुकम् एतत् किम् एतत् कन्दुकम् एतत् किम् एतत् कन्दुकम् कन्दुकं किम् एतत् कन्दुकम् किं कन्दुकम् एतत् कन्दुकम् तत् कन्दुकम् तत् कन्दुकम् तत् कन्दुकम् तत् किम् तत् कन्दुकम् कन्दुकं किम् तत् कन्दुकम् किं कन्दुकं किं कन्दुकम् तत् कन्दुकम्
अभ्यासं कुर्मः अभ्यासं कुर्मः एकम् अन्ये दण्डे मधुसूदन महोदय अस्ति वा कदलीफलं सर्वे अन्ये कृपया म्यूट् मध्ये भवन्तु कृपया अन्ये सर्वाणि छात्राणि कृपया म्यूट् मध्ये भवन्तु केवलं मधुसूदन महोदय वदतु प्रयत्नं करोतु चिन्ता मास्तु प्रयत्नं करोतु शनैः शनैः आगच्छति अस्तु न आगच्छति चेत् चिन्ता मास्तु एतत् कदली फलम् एतत् फलम् एतत् कदली फलम् प्रश्नं पृच्छतु एतत् किम् प्रश्नं ध्वनि परिवर्तयतु एतत् किम् एतत् कदली फलम् किम् एतत् कदली फलम् किं कदली फलम् एतत् कदली फलम् उत्तमम् उत्तमम् तत् कदली फलम् तत् किम् तत् कदली फलम् कदली फलं किम् तत् कदली फलम् किं कदली फलम् तत् कदली फलम् उत्तमं धन्यवादः कदली फलं फलं नास्ति फा नास्ति फलम् ओके धन्यवादः धन्यवादः महोदय अस्तु एकनिमिषम् अन्ये श्वेता रेड्डी भगिनी अस्तु महोदय कूपी औषध नपुंसकलिंग शब्द औषधं जंडूबाम एतत् औषधम् एतत् औषधं प्रश्नम् एतत् किम् एतत् किम् एतत् औषधम् किम् औषधम् एतत् औषधम् किम् औषधम् औषधं किम् एतत् औषधम् उत्तमम् उत्तमम् किम् औषधम् प्रथमं तद् औषधम् प्रथमं प्रश्नं नास्ति प्रथमं वदतु तत् औषधं तद् औषधम् तद् औषधम् औषधं तद् तद् औषधम् किं किं तद् किम् तद् औषधम् औषधं तद् किम् औषधं नास्ति पुनः एकवारं शृणोतु तत् औषधं तद् औषधं तत् औषधं तत् किं तद् औषधं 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 किं तद् औषधं किम् औषधं तद् औषधम् अस्तु धन्यवादः अस्तु महोदय प्रयत्नं करोति अस्तु धन्यवादः अग्रे नूतनछात्राः आगच्छतु अहं नाम कृष्णवेणि मैडम कृष्णवेणि भगिनी वदतु एतत् किम् प्रश्नं नास्ति प्रथमम् एतत् पुस्तकम् वदतु एतत् ध्वनि ध्वनि एतत् पुस्तकं नास्ति एतत् पुस्तकम् एतत् किम् एतत् पुस्तकम् किम् एतत् अनुराधा भगिनी कृपया कृष्णवेणी भगिनी
एतत् पुस्तकं पुस्तकम् एतत् किं प्रश्नवाक्यं किम् एतद् पुस्तकं किं पुस्तकं किम् किम् एतत् पुस्तकं एतत् किम् एतत् पुस्तकं किं पुस्तकम् एतत् पुस्तकम् उत्तराणि समानं भवति त्रीणि प्रश्नानि अस्तु तत् पुस्तकं तत् पुस्तकं तत् किम् तत् पुस्तकं पुस्तकं किम् तत् पुस्तकं तत् पुस्तकं तत् पुस्तकं किं पुस्तकं तत् पुस्तकं पुस्तकम् अस्तु अस्तु इदानीं मिश्रम अभ्यासं कुर्मः अहम् एकं चित्रं या वस्तुं दर्शयामि एतत् किम् एषः कः एषा का एतत् किं सः कः सा का तत् किं प्रश्नं पृच्छतु प्रश्नं पृच्छतु समाधानम् उत्तरं न ददातु प्रश्नं पृच्छतु सः कः सा कः एषः उत्तरं प्रश्नं पृच्छतु केवलं प्रश्नम् अभ्यासं केवलं प्रश्नम् अस्तु एषः कः तत् कः किं तत् किं तत् किम् एतत् किं तत् कोलाहलं मास्तु शीघ्रं वक्तुं न चिन्तयतु अस्तु मन्दैः शनैः प्रथमं चिन्तयतु अस्तु एतत् किम् वस्तुं दर्शयतु प्रथमम् अस्तु धन्यवादः अनन्तरम् अन्ये एकं अभ्यासं कुर्मः पेटिका का सा पेटिका एषा पेटिका प्रश्नं पेटिका अस्तु प्रश्नं एषः कः एषः कः सः कः वस्तु न दृश्यामि महोदय न पश्य ओके चषकः
एतत् कन्दुकं नास्ति एतत् किम् एतत् किम् किं कन्दुकम् एतत् कन्दुकं गृहे अस्ति वस्तु अस्ति चेत् दर्शयतु एतत् किं मां पृच्छतु गृहे अस्ति चेत् वस्तु अस्ति चेत् दूरवाणी अस्ति चेत् कूपी एषा छुरिका सुवर्णा भगिनी छुरिका दर्शयति छुरिका एषा का एषा छुरिका सा छुरिका अन्ये लेखनी एषा का एषा लेखनी सा का सा लेखनी का एषा लेखनी लेखनी का सा लेखनी अन्य अंकनी कृष्णवेणी भगिनी एषा का एषा अंकनी अंकनी का अंकनी का एषा अंकनी का सा का सा का सा का एषा का एषा का अध्यावर्गं समापयामि प्रथमं शान्तिमन्त्रं वदामि अनन्तरं प्रश्नाः अस्ति चेत् पृच्छतु सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः अस्तु प्रश्नः अस्ति चेत् पृच्छतु धन्यवादः महोदये धन्यवादः पुनर्मेलिष्यामः अग्रिमसप्ताहे भौमवासरे पुनः मेलिष्यामः सर्वे सम्यक् रूपेण अभ्यासं कुर्वन्तु गृहमध्ये एका वस्तु सर्वे वस्तु गृहे अस्ति अस्तु सः एषः सा एषा कः किम् अस्तु धन्यवादः महोदय धन्यवादः धन्यवादः महोदय